श्रीपितृस्तोत्रम् रुचिरुवाच नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतां देवैरपि हि तर्प्यन्ते ये श्राद्धेषु सधोत्तरे नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकले रूपहारैरनुत्तमैः नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्रिद्धिमात्यन्तिकीं परां नमस्येऽहं पितॄन् मर्त्ये रर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्ट लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रे रर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्येऽहं पितॄन्ये वै तर्प्यन्तेरण्यवासिभिः वन्यः श्राद्धैर्यताहारेस्तपो निर्धूतकल्मषैः नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकै धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः नमस्येऽहं पितॄन् छाध्ये राजन्यास्तर्पयन्ति यान् कव्यैरशेषैर्विधिवल्लोकद्वयफलप्रदान् नमस्येऽहं पितॄन् वैश्ये रर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितृच्छाध्ये शूद्रैरपि च भक्तितः सन्तर्प्यते जगत्कृष्णं नाम्नाख्यातः सुकालिनः नमस्येऽहं पितृच्छाध्ये पाताले ये महासुरैः सन्तर्प्यन्ते सुधाहारास्त्यक्तदम्भमदः सदा नमस्येऽहं पितृच्छाध्ये रर्चन्ते ये रसातले भोगैरशेषैर्विधिवन्नागैः कामानभीप्सुभिः नमस्येऽहं पितृच्छाध्ये सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मन्त्रे भोगसम्पत्समन्वितैः पितॄन्नमस्ये निवसन्ति साक्षात् देवलोके तमहीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतिच्छन्तो मयोपनीतं पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वराः क्लेशविमुक्तिहेतून् पितॄन्नमस्ये दिवि ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्धौ प्रादानशक्ताः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरतनानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतोरैर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च तृप्यर्ये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्रयान्तो कव्यानशेषाणि च यान्यभीष्टान्यतीवै तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता
नीले प्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देव पूर्वाण्यभितृप्तिहेतोर्स्रन्ति कव्यानि शुभाहृतानि तृप्ताश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्ष्यासि भूतान्यसुरास्तथोग्रा त्रिणाशयन्तु त्वशिवं प्रजानाम् आद्यः सुराणामरेश पूज्यास् तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवता देवैरपि हि तर्प्यन्ते ये श्राद्धेषु सधोत्तरे नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकले रूपहारैरनुत्तमैः नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्ऋद्धिमात्यन्तिकीं परां नमस्येऽहं पितॄन् मर्त्ये रर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्ट लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रे रर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्येऽहं पितॄन्ये वै तर्प्यन्तेरण्यवासिभिः वन्यः श्राद्धैर्यताहारेस्तपो निर्धूतकल्मषैः नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकै धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः नमस्येऽहं पितॄन् छाध्ये राजन्यास्तर्पयन्ति यान् कव्यैरशेषैर्विधिवल्लोकद्वयफलप्रदान् नमस्येऽहं पितॄन् वैश्ये रर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितृच्छाध्ये शूद्रैरपि च भक्तितः सन्तर्प्यते जगत्कृष्णं नाम्ना ख्यातः सुकालिनः नमस्येऽहं पितृच्छाध्ये पाताले ये महासुरैः सन्तर्प्यन्ते सुधाहारास्त्यक्तदम्भमदः सदा नमस्येऽहं पितृच्छाध्ये रर्चन्ते ये रसातले भोगैरशेषैर्विधिवन्नागैः कामानभीप्सुभिः नमस्येऽहं पितृच्छाध्ये सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मन्त्रे भोगसम्पत्समन्वितैः पितॄन्नमस्ये निवसन्ति साक्षात् देवलोके तमहीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतिच्छन्तो मयोपनीतं पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून् पितॄन्नमस्ये दिवि ये च मूर्ताः स्वधाभुजः काम्यफलाभिसन्धौ प्रादानशक्ताः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरतनानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतोरैर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च तृप्यर्ये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्र यान्तो
कव्यान शेषाणि च यान्यभीष्टान् न्यतीवैतेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीले प्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देव पूर्वाण्यभितृप्तिहेतोर्स्रन्ति कव्यानि शुभाहृतानि तृप्ताश्च ये भूतृसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्ष्यासि भूतान्यसुरास्तथोग्रा त्रिणाशयन्तु त्वशिवं प्रजानाम् आद्यः सुराणामरेश पूज्यास् तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतां देवैरपि हि तर्प्यन्ते ये श्राद्धेषु सधोत्तरे नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकले रूपहारैरनुत्तमैः नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्ऋद्धिमात्यन्तिकीं परां नमस्येऽहं पितॄन् मर्त्ये रर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्ट लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रे रर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्येऽहं पितॄन्ये वै तर्प्यन्तेरण्यवासिभिः वन्यः श्राद्धैर्यताहारेस्तपो निर्धूतकल्मषैः नमस्येऽहं पितॄन् विप्रेर्नैष्ठिकै धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः नमस्येऽहं पितॄन् छाध्ये राजन्यास्तर्पयन्ति यान् कव्यैरशेषैर्विधिवल्लोकद्वयफलप्रदान् नमस्येऽहं पितॄन् वैश्ये रर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितृच्छाध्ये शूद्रैरपि च भक्तितः सन्तर्प्यते जगत्कृष्णं नाम्ना ख्यातः सुकालिनः नमस्येऽहं पितृच्छाध्ये पाताले ये महासुरैः सन्तर्प्यन्ते सुधाहारास्त्यक्तदम्भमदः सदा नमस्येऽहं पितृच्छाध्ये रर्चन्ते ये रसातले भोगैरशेषैर्विधिवन्नागैः कामानभीप्सुभिः नमस्येऽहं पितृच्छाध्ये सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मन्त्रे भोगसम्पत्समन्वितैः पितॄन्नमस्ये निवसन्ति साक्षात् देवलोके तमहीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतिच्छन्तु मयोपनीतं पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून् पितॄन्नमस्ये दिवि ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्धौ प्रादानशक्ताः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरतनानि महागृहाणि
सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतोरेर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च तृप्यर्ये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्रयान्तो कव्यान् शेषाणि च यान्यभीष्टान् न्यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीले प्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तिहेतोर्स्रन्ति कव्यानि शुभाहृतानि तृप्ताश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्ष्यासि भूतान्यसुरास्तथोग्रा त्रिणाशयन्तु त्वशिवं प्रजानाम् आद्यः सुराणामरेश पूज्यास् तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवता देवैरपि हि तर्प्यन्ते ये श्राद्धेषु सधोत्तरे नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकले रूपहारैरनुत्तमैः नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्रिद्धिमात्यन्तिकीं परां नमस्येऽहं पितॄन् मर्त्ये रर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्ट लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रे रर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्येऽहं पितॄन्येवै तर्प्यन्तेरण्यवासिभिः वन्यः श्राद्धैर्यताहारैस्तपो निर्धूतकल्मषैः नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकै धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः नमस्येऽहं पितॄन् छाध्ये राजन्यास्तर्पयन्ति यान् कव्यैरशेषैर्विधिवल्लोकद्वयफलप्रदान् नमस्येऽहं पितॄन् वैश्ये रर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितृच्छाध्ये शूद्रैरपि च भक्तितः सन्तर्प्यते जगत्कृष्णं नाम्ना ख्यातः सुकालिनः नमस्येऽहं पितृच्छाध्ये पाताले ये महासुरैः सन्तर्प्यन्ते सुधाहारास्त्यक्तदम्भमदः सदा नमस्येऽहं पितृच्छाध्ये रर्चन्ते ये रसातले भोगैरशेषैर्विधिवन्नागैः कामानभीप्सुभिः नमस्येऽहं पितृच्छाध्ये सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मन्त्रे भोगसम्पत्समन्वितैः पितॄन्नमस्ये निवसन्ति साक्षात् देवलोके तमहीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतिच्छन्तो मयोपनीतं
पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून् पितॄन्नमस्ये दिव्ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्धौ प्रादानशक्ताः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरतनानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतोरैर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च तृप्यर्ये भुञ्जते विप्रशरीरसस्ताः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्रयान्तो कव्यान् शेषाणि च यान्यभीष्टान् न्यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीले प्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देव पूर्वाण्यभितृप्तिहेतोर्स्रन्ति कव्यानि शुभाहृतानि तृप्ताश्च ये भूतृसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्ष्यासि भूतान्यसुरास्तथोग्रा त्रिणाशयन्तु त्वशिवं प्रजानाम् आद्यः सुराणामरेश पूज्यास् तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतां देवैरपि हि तर्प्यन्ते ये श्राद्धेषु सधोत्तरे नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकले रूपहारैरनुत्तमैः नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्रिद्धिमात्यन्तिकीं परां नमस्येऽहं पितॄन् मर्त्ये रर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्ट लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रे रर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्येऽहं पितॄन्ये वै तर्प्यन्तेरण्यवासिभिः वन्यः श्राद्धैर्यताहारेस्तपो निर्धूतकल्मषैः नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकै धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः नमस्येऽहं पितॄन् छाध्ये राजन्यास्तर्पयन्ति यान् कव्यैरशेषैर्विधिवल्लोकद्वयफलप्रदान् नमस्येऽहं पितॄन् वैश्ये रर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितृच्छाध्ये शूद्रैरपि च भक्तितः सन्तर्प्यते जगत्कृष्णं नाम्ना ख्यातः सुकालिनः नमस्येऽहं पितृच्छाध्ये पाताले ये महासुरैः सन्तर्प्यन्ते सुधाहारास्
त्यक्तदम्भमदेः सदा नमस्येऽहं पितृच्छाध्ये रर्चन्ते ये रसातले भोगैरशेषैर्विधिवन्नागैः कामानभीप्सुभिः नमस्येऽहं पितृच्छाध्ये सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मन्त्रे भोगसम्पत्समन्वितैः पितॄन्नमस्ये निवसन्ति साक्षात् देवलोके तमहीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतिच्छन्तो मयोपनीतं पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वराः क्लेशविमुक्तिहेतून् पितॄन्नमस्ये दिवि ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्धौ प्रादानशक्ताः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरतनानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतोरैर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च तृप्यर्ये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्रयान्तो कव्यान् शेषाणि च यान्यभीष्टान् न्यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीले प्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देव पूर्वाण्यभितृप्तिहेतोर्स्रन्ति कव्यानि शुभाहृतानि तृप्ताश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्ष्यासि भूतान्यसुरास्तथोग्रा त्रिणाशयन्तु त्वशिवं प्रजानाम् आद्यः सुराणामरेश पूज्यास् तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतां देवैरपि हि तर्प्यन्ते ये श्राद्धेषु सधोत्तरे नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकले रूपहारैरनुत्तमैः नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्रिद्धिमात्यन्तिकीं परां नमस्येऽहं पितॄन् मर्त्ये रर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्ट लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रे रर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्येऽहं पितॄन्ये वै तर्प्यन्तेरण्यवासिभिः वन्यः श्राद्धैर्यताहारैस्तपो निर्धूतकल्मषैः नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकै धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः नमस्येऽहं पितॄन् छाध्ये राजन्यास्तर्पयन्ति यान्
कव्यैरशेषैर्विधिवल्लोकद्वयफलप्रदान् नमस्सेऽहं पितॄन् वैश्ये रर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्सेऽहं पितृच्छाध्ये शूद्रैरपि च भक्तितः संतर्प्यते जगत्कृष्णं नाम्ना ख्यातः सुकालिनः नमस्सेऽहं पितृच्छाध्ये पाताले ये महासुरेः संतर्प्यन्ते सुधाहारास्त्यक्तदम्भमदेः सदा नमस्सेऽहं पितृच्छाध्ये रर्चन्ते ये रसातले भोगैरशेषैर्विधिवन्नागैः कामानभीप्सुभिः नमस्सेऽहं पितृच्छाध्ये सर्पैः संतर्पितान् सदा तत्रैव विधिवन्मन्त्रे भोगसम्पत्समन्वितैः पितॄन्नमस्ये निवसन्ति साक्षात् देवलोके तमहीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतिच्छन्तो मयोपनीतं पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वराः क्लेशविमुक्तिहेतून् पितॄन्नमस्ये दिवि ये च मूर्ताः स्वधाभुजः काम्यफलाभिसन्धौ प्रादानशक्ताः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरतनानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतोरैर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च तृप्यर्ये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्रयान्तो कव्यान् शेषाणि च यान्यभीष्टान्यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीले प्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तिहेतोर्स्रन्ति कव्यानि शुभाहृतानि तृप्ताश्च ये भूतृसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्ष्यासि भूतान्यसुरास्तथोग्रा त्रिणाशयन्तु त्वशिवं प्रजानाम् आद्यः सुराणामरेश पूज्यास् तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः नमस्सेऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतां देवैरपि हि तर्प्यन्ते ये श्राद्धेषु सधोत्तरे नमस्सेऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्सेऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकले रूपहारैरनुत्तमैः नमस्सेऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्रिद्धिमात्यन्तिकीं परां नमस्सेऽहं पितॄन् मर्त्ये रर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्ट लोकपुष्टिप्रदायिनः नमस्सेऽहं पितॄन् विप्रे रर्चन्ते भुवि ये सदा
वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्येऽहं पितॄन्येवै तर्प्यन्तेरण्यवासिभिः वन्यः श्राद्धैर्यताहारेस्तपो निर्धूतकल्मषैः नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकै धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः नमस्येऽहं पितॄन् छाध्ये राजन्यास्तर्पयन्ति यान् कव्यैरशेषैर्विधिवल्लोकद्वयफलप्रदान् नमस्येऽहं पितॄन् वैश्ये रर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितृच्छाध्ये शूद्रैरपि च भक्तितः सन्तर्प्यते जगत्कृष्णं नाम्ना ख्यातः सुकालिनः नमस्येऽहं पितृच्छाध्ये पाताले ये महासुरैः सन्तर्प्यन्ते सुधाहारास्त्यक्तदम्भमदः सदा नमस्येऽहं पितृच्छाध्ये रर्चन्ते ये रसातले भोगैरशेषैर्विधिवन्नागैः कामानभीप्सुभिः नमस्येऽहं पितृच्छाध्ये सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मन्त्रे भोगसम्पत्समन्वितैः पितॄन्नमस्ये निवसन्ति साक्षात् देवलोके तमहीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतिच्छन्तो मयोपनीतम् पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून् पितॄन्नमस्ये दिवि ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्धौ प्रादानशक्ताः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरतनानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतोरैर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च तृप्यर्ये भुञ्जते विप्रशरीरसस्ताः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्रयान्तो कव्यान् शेषाणि च यान्यभीष्टान् न्यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीले प्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तिहेतोर्स्रन्ति कव्यानि शुभाहृतानि तृप्ताश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्ष्यासि भूतान्यसुरास्तथोग्रा त्रिणाशयन्तु त्वशिवं प्रजानाम् आद्यः सुराणामरेश पूज्यास् तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतां देवैरपि हि तर्प्यन्ते ये श्राद्धेषु सधोत्तरैः नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे
सिद्धा संतर्पयन्ति यान् श्राद्धेषु दिव्यः सकले रूपहारैरनुत्तमे नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवीं तन्मयत्वेन वाञ्छद्भिर्रिद्धिमात्यन्तिकीं परां नमस्येऽहं पितॄन् मर्त्ये रर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्ट लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रे रर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्येऽहं पितॄन्येवै तर्प्यन्तेरण्यवासिभिः वन्यः श्राद्धैर्यताहारेस्तपो निर्धूतकल्मषैः नमस्येऽहं पितॄन् विप्रेर्नैष्ठिकै धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः नमस्येऽहं पितॄन् छाध्ये राजन्यास्तर्पयन्ति यान् कव्यैरशेषैर्विधिवल्लोकद्वयफलप्रदान् नमस्येऽहं पितॄन् वैश्ये रर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितृच्छाध्ये शूद्रैरपि च भक्तितः सन्तर्प्यते जगत्कृष्णं नाम्नाख्यातः सुकालिनः नमस्येऽहं पितृच्छाध्ये पाताले ये महासुरैः सन्तर्प्यन्ते सुधाहारास्त्यक्तदम्भमदः सदा नमस्येऽहं पितृच्छाध्ये रर्चन्ते ये रसातले भोगैरशेषैर्विधिवन्नागः कामानभीप्सुभिः नमस्येऽहं पितृच्छाध्ये सर्पः सन्तर्पितान् सदा तत्रैव विधिवन्मन्त्रे भोगसम्पत्समन्वितैः पितॄन्नमस्ये निवसन्ति साक्षात् देवलोके तमहीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतिच्छन्तो मयोपनीतं पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून् पितॄन्नमस्ये दिवि ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्धौ प्रादानशक्ताः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरतनानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतोरैर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च तृप्यर्ये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्रयान्तो कव्यान् शेषाणि च यान्यभीष्टान् न्यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीले प्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देव पूर्वाण्यभितृप्तिहेतोर्स्रन्ति कव्यानि शुभाहृतानि तृप्ताश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्ष्यासि भूतान्यसुरास्तथोग्रा
त्रिणाशयन्तु त्वशिवं प्रजानाम् आद्यः सुराणामरेश पूज्यास् तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः। नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवता देवैरपि हि तर्प्यन्ते ये श्राद्धेषु सधोत्तरे। नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः। नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकले रूपहारैरनुत्तमैः। नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्रिद्धिमात्यन्तिकीं परां। नमस्येऽहं पितॄन् मर्त्ये रर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्ट लोकपुष्टिप्रदायिनः। नमस्येऽहं पितॄन् विप्रे रर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः। नमस्येऽहं पितॄन्ये वै तर्प्यन्तेरण्यवासिभिः वन्यः श्राद्धैर्यताहारेस्तपो निर्धूतकल्मषैः। नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकै धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः। नमस्येऽहं पितॄन् छाध्ये राजन्यास्तर्पयन्ति यान् कव्यैरशेषैर्विधिवल्लोकद्वयफलप्रदान्। नमस्येऽहं पितॄन् वैश्ये रर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः। नमस्येऽहं पितृच्छाध्ये शूद्रैरपि च भक्तितः सन्तर्प्यते जगत्कृष्णं नाम्ना ख्यातः सुकालिनः। नमस्येऽहं पितृच्छाध्ये पाताले ये महासुरैः सन्तर्प्यन्ते सुधाहारास्त्यक्तदम्भमदः सदा। नमस्येऽहं पितृच्छाध्ये रर्चन्ते ये रसातले भोगैरशेषैर्विधिवन्नागैः कामानभीप्सुभिः। नमस्येऽहं पितृच्छाध्ये सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मन्त्रे भोगसम्पत्समन्वितैः। पितॄन्नमस्ये निवसन्ति साक्षात् देवलोके तमहीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतिच्छन्तो मयोपनीतं। पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वराः क्लेशविमुक्तिहेतून्। पितॄन्नमस्ये दिवि ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्धौ प्रादानशक्ताः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान्। सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरतनानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतोरैर्गन्धादिना पुष्टिमितो व्रजन्तु। येषां हुतेऽग्नौ हविषा च तृप्यर्ये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्रयान्तो। कव्यान् शेषाणि च यान्यभीष्टान्यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु। दिने दिने ये प्रतिगृह्णतेर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं। पूज्या द्विजानां कुमुदेन्दुभासो
ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीले प्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देव पूर्वाण्यभितृप्तिहेतोर्स्रन्ति कव्यानि शुभाहृतानि तृप्ताश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्ष्यासि भूतान्यसुरास्तथोग्रा त्रिणाशयन्तु त्वशिवं प्रजानाम् आद्यः सुराणामरेश पूज्यास् तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवता देवैरपि हि तर्प्यन्ते ये श्राद्धेषु सधोत्तरे नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकले रूपहारैरनुत्तमैः नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्रिद्धिमात्यन्तिकीं परां नमस्येऽहं पितॄन् मर्त्य रर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्ट लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रैरर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्येऽहं पितॄन्ये वै तर्प्यन्तेरण्यवासिभिः वन्यः श्राद्धैर्यताहारैस्तपो निर्धूतकल्मषैः नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकै धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः नमस्येऽहं पितॄन् छाध्ये राजन्यास्तर्पयन्ति यान् कव्यैरशेषैर्विधिवल्लोकद्वयफलप्रदान् नमस्येऽहं पितॄन् वैश्ये रर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितृच्छाध्ये शूद्रैरपि च भक्तितः सन्तर्प्यते जगत्कृष्णं नाम्ना ख्यातः सुकालिनः नमस्येऽहं पितृच्छाध्ये पाताले ये महासुरैः सन्तर्प्यन्ते सुधाहारास्त्यक्तदम्भमदः सदा नमस्येऽहं पितृच्छाध्ये रर्चन्ते ये रसातले भोगैरशेषैर्विधिवन्नागैः कामानभीप्सुभिः नमस्येऽहं पितृच्छाध्ये सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मन्त्रे भोगसम्पत्समन्वितैः पितॄन्नमस्ये निवसन्ति साक्षात् देवलोके तमहीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतिच्छन्तु मयोपनीतं पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून् पितॄन्नमस्ये दिवि ये च मूर्ताः स्वधाभुजः काम्यफलाभिसन्धौ प्रादानशक्ताः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरत्नानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतोरैर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च तृप्यर्ये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च
कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्रयान्तो कव्यान् शेषाणि च यान्यभीष्टान्यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीले प्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देव पूर्वाण्यभितृप्तिहेतोर्स्रन्ति कव्यानि शुभाहृतानि तृप्ताश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्ष्यासि भूतान्यसुरास्तथोग्रा त्रिणाशयन्तु त्वशिवं प्रजानाम् आद्यः सुराणामरेश पूज्यास् तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतां देवैरपि हि तर्प्यन्ते ये श्राद्धेषु सधोत्तरे नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकले रूपहारैरनुत्तमैः नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्रिद्धिमात्यन्तिकीं परां नमस्येऽहं पितॄन् मर्त्ये रर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्ट लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रे रर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्येऽहं पितॄन्ये वै तर्प्यन्तेरण्यवासिभिः वन्यः श्राद्धैर्यताहारेस्तपो निर्धूतकल्मषैः नमस्येऽहं पितॄन् विप्रेर्नैष्ठिकै धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः नमस्येऽहं पितॄन् छाध्ये राजन्यास्तर्पयन्ति यान् कव्यैरशेषैर्विधिवल्लोकद्वयफलप्रदान् नमस्येऽहं पितॄन् वैश्ये रर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितृच्छाध्ये शूद्रैरपि च भक्तितः सन्तर्प्यते जगत्कृष्णं नाम्ना ख्यातः सुकालिनः नमस्येऽहं पितृच्छाध्ये पाताले ये महासुरैः सन्तर्प्यन्ते सुधाहारास्त्यक्तदम्भमदः सदा नमस्येऽहं पितृच्छाध्ये रर्चन्ते ये रसातले भोगैरशेषैर्विधिवन्नागैः कामानभीप्सुभिः नमस्येऽहं पितृच्छाध्ये सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मन्त्रे भोगसम्पत्समन्वितैः पितॄन्नमस्ये निवसन्ति साक्षात् देवलोके तमहीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतिच्छन्तो मयोपनीतं पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून् पितॄन्नमस्ये दिवि ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्धौ प्रादानशक्ताः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान्
सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरतनानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतोरैर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च तृप्यर्ये भुञ्जते विप्रशरीरसस्ताः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्रयान्तो कव्यान् शेषाणि च यान्यभीष्टान् न्यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीले प्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तिहेतोर्स्रन्ति कव्यानि शुभाहृतानि तृप्ताश्च ये भूतृसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्ष्यासि भूतान्यसुरास्तथोग्रा त्रिणाशयन्तु त्वशिवं प्रजानाम् आद्यः सुराणाममरेश पूज्यास् तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः।